LibreOffice Impress परिचयः इत्यस्मिन् पाठे स्वागतम्। पाठेस्मिन् पठामः LibreOffice Impress परिचयम्, Impress मध्ये विविध टूलबार्स, नूतन प्रस्तुतिः कथं निर्मातव्या, MS PowerPoint प्रस्तुतित्वेन कथं रक्ष्यम्, MS PowerPoint प्रस्तुतिः कथं उद्घाट्या, Impress मध्ये PDF प्रलेखत्वेन निर्यातनं कथम् इति। LibreOffice Impress LibreOffice संपुटस्य प्रस्तुति व्यवस्थापकः अस्ति। प्रभावी प्रस्तुतिः निर्मातुम् इदं उपयुज्यते। इदं Microsoft Office PowerPoint इति अनेन समम्। LibreOffice Impress इति मुक्तप्रभवः निःशुल्कं उपयोक्तुं वितरितुं च स्वायत्त तन्त्रांशः अस्ति। LibreOffice संपुटस्य प्रारम्भार्थं भवान् ऑपरेटिंग सिस्टमत्वेन Microsoft Windows 2000 तस्य प्रगत संस्करणं च यथा MS Windows XP अथवा MS Windows 7 अथवा GNU Linux उपयोक्तुं शक्नोति। अत्र वयं ऑपरेटिंग सिस्टमत्वेन GNU Linux LibreOffice संपुट संस्करणं 334 च उपयुञ्ज्महे। भवत् समीपे LibreOffice संपुटं संस्थापितं नास्ति चेत् Synaptic Package Manager उपयुज्य Impress संस्थापयितुं शक्यम्। Synaptic Package Manager इत्यस्य अधिकज्ञानार्थं कृपया एतत् जालपुटे ट्यूटोरियल्स पश्यतु। एतत् जालपुटस्थाः सूचनाः अनुसृत्य च LibreOffice संपुटं अवारोपयतु। LibreOffice संपुटस्य प्रथम पाठे सविवरणं सूचनाः उपलभ्यन्ते। स्मरतु, संस्थापन समये Impress संस्थापयितुं कंप्लीट पर्यायं चिनोतु। यदि भवता आदावेव LibreOffice संपुटं संस्थापितं तर्हि पटलस्य उपरितन वामकोणे Applications पर्यायं नुदित्वा ततः च Office ततः च LibreOffice पर्यायं नुदित्वा भवान् LibreOffice Impress प्राप्स्यति। विविध LibreOffice अंगैः सह नूतन संवादपिटकः उद्घटति। LibreOffice Impress प्रतिगन्तुं Presentation अंगं नुदतु। नूतन संवादपिटके Create इत्यत्र नुदतु। इदं मुख्ये Impress गवाक्षे एकं रिक्तं प्रलेखम् उद्घाटयत्। अधुना Impress गवाक्षस्य मुख्यांगानां विषये पठामः। Impress गवाक्षस्य विविध टूलबार्स सन्ति यथा टाइटल बार, मेन्यू बार, स्टैंडर्ड टूलबार, फॉर्मेटिंग बार, स्टेटस बार च। वयं पाठ प्रगतिगुणं टूलबार विषये अधिकं पठामः। अधुना वयं अस्माकं प्रथम प्रस्तुतिं कर्तुं सिद्धाः। अधुना संचिकां पिदधातु। तन्निमित्तं गच्छामः एप्लीकेशंस, ऑफिस नुदामः, ततः LibreOffice Impress नुदामः। From Template इत्यत्र नुदतु। Recommendation of a Strategy चिनोतु। Next इत्यत्र नुदतु। Select a Slide Design drop-down मध्ये Presentation Backgrounds चिनोतु। ततः Blue Border चिनोतु। Select an Output Medium field मध्ये Original चिनोतु। Next पिंजम नुदतु। इदं सोपानं अवसर्पिणी संधिं निर्मातुं भवति। सर्व पर्यायान् यथावत् स्थापयतु। Next इत्यत्र नुदतु। What is your name क्षेत्रे भवान् स्वनाम अथवा संस्थानाम लेखितुं शक्नोति। अहम् A1 Services टङ्कयामि। What is the subject of your presentation क्षेत्रे Benefits of Open Source इति टङ्कयतु। Next इत्यत्र नुदतु। इदं सोपानं प्रस्तुतिं वर्णयति। सर्व पर्यायाः उत्सर्गेण चीयन्ते। किमपि मा परिवर्तयतु। तानि प्रस्तुतये प्रतिरूप शीर्षकाणि सन्ति। Create नुदतु। अधुना LibreOffice Impress मध्ये भवता भवदीया प्रथम प्रस्तुतिः निर्मिता अस्ति। अधुना वयं पश्यामः प्रस्तुतिः कथं रक्षा इति। File तथा च Save नुदतु। Save संवादपिटकः उद्घटेत्। वयं Sample Impress त्वेन इमां संचिकां रक्षामः। Save पिञ्जं नुदामः च। लक्षयतु यत् extension .odp इति अनेन सह Impress Open Document Format रक्षितं भवेत्। अधुना वयं संचिकां पिदधामः। प्रस्तुतिं पिधातुं File तथा च Close नुदतु। अग्रे पठामः Microsoft PowerPoint प्रस्तुतित्वेन LibreOffice Impress प्रस्तुतिः कथं रक्षा इति। Sample Impress प्रस्तुतिं पुनः उद्घाटयामः। File तथा च Open नुदतु। Sample Impress चिनोतु च।
उत्सर्गेण LibreOffice Impress Open Document Format मध्ये प्रलेखान रक्षति। Microsoft PowerPoint त्वेन प्रस्तुतिं रक्षितुं File तथा च Save As नुदतु। संचिका पर्यायेषु Microsoft PowerPoint चिनोतु। संचिकां रक्षितुं स्थानं चिनोतु। Save पिञ्जं नुदतु। Keep Current Format पिञ्जं नुदतु। एषा संचिका इदानीं PPT त्वेन रक्षिता। एतां संचिकां पिधातुं File तथा च Close नुदामः। अग्रे वयं पश्यामः LibreOffice Impress मध्ये Microsoft PowerPoint प्रस्तुतिः कथं उद्घाट्या इति। File तथा च Open नुदतु। इष्टां PPT संचिकां गवेषयतु। संचिकां चिनोतु। Open नुदतु। अन्ते वयं पठामः यत् PDF संचिकायां LibreOffice Impress प्रस्तुतिः कथं निर्यातव्या इति। File तथा च Export as PDF नुदतु। PDF Options संवादपिटके अन्य सर्व पर्यायान् यथावत् स्थापयतु। Export पिञ्जं नुदतु च। File Name क्षेत्रे Sample Impress इति टङ्कयतु। Save in Folder क्षेत्रे यत्र भवान् संचिकां रक्षितुम् इच्छति तत् स्थानं चिनोतु। Save इत्यत्र नुदतु। प्रलेखः इदानीं PDF संचिकात्वेन उत्पीठे रक्षितः। अत्र LibreOffice Impress विषयकं ट्यूटोरियल समाप्यते। अस्माभिः पठितं संक्षेपेण LibreOffice Impress परिचयः, Impress मध्ये विविध टूलबार्स, नूतन प्रस्तुतिः कथं निर्मातव्या, MS PowerPoint प्रस्तुतित्वेन कथं रक्षम्, MS PowerPoint प्रस्तुतिः कथं उद्घाट्या, Impress मध्ये PDF प्रलेखत्वेन निर्यातनं कथं इति। व्यापिका परीक्षा। नूतन प्रलेखं उद्घाटयतु। प्रथम अवसर्पिण्यां किञ्चित् लिखतु। MS PowerPoint प्रलेखत्वेन तं रक्षतु, पिदधातु च। अस्माभिः दृष्टां संचिकां पुनः उद्घाटयतु। अधस्तनसंधाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकन ट्यूटोरियल प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैंडविड्थ नास्ति तर्हि अवारोप्य तद् द्रष्टुं शक्यम्। स्पोकन ट्यूटोरियल प्रकल्पगणः स्पोकन ट्यूटोरियल्स उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि ददाति। कृपया अधिकज्ञानार्थं contact@spoken-tutorial.org संपर्कं करोतु। स्पोकन ट्यूटोरियल इति टॉक टू अ टीचर प्रकल्पभागः असौ नेशनल मिशन ऑन एजुकेशन थ्रू आईसीटी MHRD भारत सर्वकारेण सहायीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठार्थं घाग नन्दिन्या योगदानं कृतम्। संपर्कार्थं धन्यवादाः।